ॐ नमो नारायणाय। वैकुण्ठवर्धितबलोधभवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान्। स्थास्नोनि भूरुहमयानि तथा तिरश्चां जातिं मनुष्यनिवहानपि देवभेदान्। मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्दामतामसपदार्थविदानदोन तेने त्वदीयचरणस्मरणं विशुद्ध्यै। तावत् ससर्ज मनसा सनकं सनन्दं भूयं सनातनमुनिं च सनत्कुमारम्। ते सृष्टिकर्मणि तु तेन नियुज्यमाना त्वत्पादभक्तिरसिका जगृहुर्नवाणी। तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यदो जनिमृडो भवदेकदेश। नामानि मे कुरु पदानि च हा विरिञ्जेत्यादोरुरोध किल तेन स रुद्रनामा। एकादशाह्वयतया च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुम्न प्राह प्रजाविरचनाय च सादरं तम्। रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घ सम्पूर्यमाण भुवनत्रयभीतचेताः मामा प्रजासृज तपश्चरमङ्गलायेत्याचष्टतं कमलभूर्भवदीरितात्मा। तस्याधसर्गरसिकस्य मरीचिरत्री तत्राङ्गिराक्रतुमुनिपुलः पुलस्त्य अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासा। धर्मादिकानभिसृजन्नधकर्मदं च वाणीं विधाय विधिरङ्गजसङ्गुलोऽभूत्। त्वद्बोधिते सनकदक्षमुखैस्तनूजै उद्बोधितश्च विररामतमो विमुञ्जन्। वेदान् पुराणनिवहानपि सर्वविद्या कुर्वन्निजाननगणा चतुराननोऽसौ। पुत्रेषु तेषु विनिधाय ससर्गवृद्धि अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत्। जानन्नुपायमधदेहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्यां। ताभ्यां च मानुषकुलानि विवर्धयस्त्वं गोविन्द मारुतपुरेश निरुन्धिरोगान्।